कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीन्नामवित्रयवतु। घनेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। இன்னைக்கு நாராயண் சூக்தம் ரிவைஸ் பண்ணிட்டு நாளைக்குலேருந்து we will start with Rudram. So I just quickly நான் சொல்கிறேன், திருப்பி சொல்லுங்க, ஜஸ்ட் ரிவைஸ். அனுராதா, அனுராதா நட்ராஜன் இருக்கீங்களா? அர்ணவ். ஓம் சஹனா பவது. இருக்கீங்களா? Okay, Arnav, I will call you. Sahana भवतु। सहना भवतु। அர்ணவ், நான் கூப்பிடுறேன் நெக்ஸ்ட். சொல்லுங்க ஜி. सहना भवतु। सहना भवतु। सहनौ भुनक्तु। सहनौ भुनक्तु। नमस्ते जी। सहनौ भुनक्तु। सह वीर्यं करवावहै। सह वीर्यं करवावहै। सह वीर्यं करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। तेजस्विनावतीतमस्तु मा विद्विषावहै। तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। परमं पदम्। परमं पदम्। परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। अर्णव। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यान्तेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायण परब्रह्म तत्त्वं नारायणः परः। नारायण परं ब्रह्म तत्त्वं नारायणः परः। भुवनेश्वरी विश्वनाथन। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं श्रूयते दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रें तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रें तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रें तं विश्वशम्भुवम्। समुद्रेन्तं डबुள் इंटोनेशन கிடையாது. अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। बालसुब्रह्मण्यन्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाश हृदयं सभ्यधोमुखम्। पद्मकोशप्रतीकाश हृदयं सभ्यधोमुखम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोश प्रतीकाशं हृदयं साप्यधोमुखम्। प्रतीकाशगुं हृदयं चाप्यधोमुखम्। साप्यधोमुखम्। திருப்பி சொல்லுங்க. பத்மகோஷ பிரதீகாசகும் ஹிருதயம் சப்யதோமுகம். பத்மகோஷ பிரதீகாசகும் ஹிருதயம் சப்யதோமுகம். சப்யதோ இல்ல சாப்யதோ. ஓகே. अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरितिष्ठति। अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरितिष्ठति। अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरितिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। विश्वस्यायतनं महत्। विश्वस्यायतनं महत्। विश्वस्यायतनं महत्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। भुवनेश्वरी गुरुशंकर। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। सोऽग्रभुः विभजन् तिष्ठन्नाहारमजरः कविः। सोऽग्रभुः विभजन् तिष्ठन् विभजन् तिष्ठन् Sorry, Ji, can you say that again? नाहारमजरः कविः। नाहारमजरः कविः। सोऽग्रभुक् विभजन् तिष्ठन् नाहारमजरः कविः। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य। रश्मयस्तस्य सन्तता। रश्मयस्तस्य सन्तता। निर्यगूर्ध्वमदस्साय तस्यमस्तस्य रश्मयस्तस्य सन्तता। रश्मयस्तस्य सन्तता। दिर्यगूर्ध्वमदस्साय रश्मयस्तस्य सन्तता। सन्तापयति स्वं देहमापादतलमस्तकः। सन्तापयति स्वं देहमापादतलमस्तकः। तलमस्तकः। तलमस्तकः। सन्धापयति स्वयं देहमापादतलमस्तकः। सन्धापयति स्वं देहमापादतलमस्तकः। ब्रह्म तिर्यगूर्ध्वमदशायी रश्मयस्त ओके सॉरी तस्य मध्ये वर्ष्णिशिका अनीयो ऊर्ध्वा व्यवस्थितः। तस्य मध्ये वर्णिशिका अनीयो माभ्यवस्थितः। तस्य मध्ये वर्णिशिका अनीयो ओद्माभ्यवस्थितः। अनीयो ऊर्ध्वा व्यवस्थितः। अनीयो ऊर्ध्वा व्यवस्थितः। अनीयो ऊर्ध्वा व्यवस्थितः। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीवारशोकवत्तन्वी पीताभा आस्वत्यनुपमा। नीवारशोकवत्तन्वी पीताभा आस्वत्यनुपमा। சொல்லு. பிரம்மு ஜி சாரி ஜி சடனா கட் ஆயிடுச்சு. சொல்லு. நீவாரசோகவத்தன்வி பீதாபா ஆஸ்வத்யனுபமா. निवारशुकवत्तन्वी पीताभा आस्वत्यनुपमा। निवारशुकवत्तन्वी पीताभा आस्वत्यनुपमा। तस्या शिखाया मध्ये परमा आत्मा व्यवस्थितः। तस्मा आशिकाया मध्ये तस्या आशिकाया मध्ये परमा आत्मा व्यवस्थितः। तस्या आशिकाया मध्ये परमा आत्मा व्यवस्थितः। गोविंदराजन बी. नमस्कार गुरुजी. सब्रह्म सशिवः सहरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। सब्रह्म सशिव सहरि स्येन्द्रस्योक्षर परमः स्वराट् परमस्वराट्। सब्रह्म सशिव सहरि सचेन्द्रस्योत्र परमस्वराट्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऋतगुं सत्यं परं ब्रह्मं पुरुषं कृष्णपिङ्गलम्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। गीता। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवम् अक्षरं परमं पदम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदगुं पुरुषं तद् विश्वमुपजीवति। विश्वमेवेदं पुरुषं तं पुरुषं तद् विश्वमुपजीवति। पुरुषस्तद्विश्वमुपजीवति। पुरुषस्तद्विश्वमुपजीवति। गोपालकृष्णन अय्यर। पथिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पथिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणं परं ब्रह्म तत्त्वं नारायणः परः। नारायणं परं ब्रह्म तत्त्वं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणं परो नारायणः परो ध्याता ध्यानं नारायणः परः। जयेन्द्रन। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। जयेन्द्रन। कलाराजन। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। कोलाहलम्। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। कोलप्पन्। अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरितिष्ठति। विदस्यान्ते अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरितिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभं सन्ददगुं शिलाभिक्षु लम्बस्य कोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। Okay, Lakshmi Ramanan. तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। सोऽग्रबुः विभजन् तिष्ठन् नाहारमजरः कविः। सोऽग्रबुः विभजन् तिष्ठन् नाहारमजरः कविः। सोऽग्रबुः विभजन् तिष्ठन् नाहारमजरः कविः। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। संतापयति स्वं देहमापादतलमस्तकः। संतापयति स्वं देहमापादतलमस्तकः। संतापयति स्वं देहमापादतलमस्तकः। तस्य मध्ये वर्णिशिका अनीयो ऊर्ध्वा व्यवस्थितः। तस्य मध्ये वर्णिशिका अनीयोर्ध्वा व्यवस्थितः। तस्य मध्ये वर्णिशिका अनीयोर्ध्वा व्यवस्थितः। मणिसुन्दर। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। निवारशोकवत्तन्वी पीताभा आस्वत्यनुपमा। निवारशोकवत्तन्वी पीताभास्वत्यनुपमा। निवारशोकवत्तन्वी पीताभास्वत्यनुपमा। तस्या शिखाया मध्ये परमा आत्मा व्यवस्थितः। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। नामगिरि रवीन्द्रन्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वासं विश्वशम्भुवम्। सहस्रशीर्षं देवं विश्वासं विश्वशम्भुवम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वं नारायणं देवमक्षरं परमं पदम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम्। विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं। विश्वतः परमा नित्यं विश्वं नारायणगुं हरिं। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति। विश्वमेवेदं पुरुषस्तदित् विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। प्रेमा। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। नारायणपरं ब्रह्म तत्त्वं नारायणः परः। पद्मावती। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा। Pankaja Mahesh. Antarbahishcha tat sarvam vyapya narayanasthitah. अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। रामकृष्णन राममूर्ति। अधो निष्ट्यावितस्त्यां तेनाभ्यामुपरितिष्ठति। अधो निष्ट्यावितस्यान्तेनाभ्यामुपरितिष्ठति। अधो निष्ट्यावितस्यान्तेनाभ्यामुपरितिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वप्रतिष्ठितम्। राघवन्। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। राघवन्। राघवन्। रमेश नारायण स्वामी। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः। सोऽग्रबुह्विभजन् तिष्ठन्नाहारमझरः कविः। सोऽग्रबुह्विभजन् तिष्ठन्नाहारमजरः कविः। सोऽग्रबुह्विभजन् तिष्ठन्नाहारमजरः कविः। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता। सन्तापयति स्वं देहमापादतलमस्तकः। सन्तापयति स्वं देहमापादतलमस्तकः। सन्तापयति स्वं देहमापादतलमस्तकः। तस्य मध्ये இல்ல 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 சந்தாபயஸ்தி சொல்லி முடிச்சிரும். सन्तापयति स्वं देहमापाततलं ततः तलमस्तकः तलमस्तकः स्तकः तलमस्तकः। ஃபுல் லைன் சொல்லுங்க. सन्तापयति स्वं देवमापाततलमस्तकः सन्तापयति स्वं देहमापाततलमस्तकः। ராஜசேகர் சுப்பிரமணியன் हरि ओम जी। तस्य मध्ये वर्णिशिका अनीयो ऊर्ध्वा व्यवस्थितः। तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः। तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः। नीलतो यतमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा। नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा। निवारशोकवत्तन्वी पीताभा आस्वत्यनुपमा। निवारसुगवत्तन्वी पीताभास्वत्यनुपमा। निवारसुगवत्तन्वी पीताभास्वत्यनुपमा। तस्या शिखाया मध्ये परमा आत्मा व्यवस्थितः। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। रामकृष्ण। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। हरि ओम जी। सॉरी जी, लाइन कट आयिट्टु। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। नारायणाय विद्महे वासुदेवाय धीमहि। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। Okay, thank you. நாளைக்கு we will start with Rudram Namakam. ஸோ ருத்ரம் வந்து ரெண்டு போர்ஷன் இருக்கு, நமக்கம் இருக்கு, சமக்கம் இருக்கு. So will start with Namakam tomorrow. ரெண்டு விஷயம். ஒன்று புரியல. லகுன்யாசம்னு ஒன்று இருக்கு ருத்ரம்ல. உண்டு, அது சொல்லித்தர போறோம் கடைசியில் சொல்லித்தரோம். அஸ்து மோதய. மகன்யாசமும் இருக்கு, அதுவும் கத்துக்கலாம். ரெண்டு விஷயம். ஒன்று, சொல்ல வந்தேன் மறந்து போயிட்டேன். ருத்ரம் நமகம் சொன்னேன். இல்லை, வேற ஏதோ ரெண்டு சொல்லணும்னு நினச்சேன். எனிவே நாளைக்கு will start with Namakam. Okay, I don't, ஏதோ ரெண்டு சொல்லணும்னு நினச்சேன், ஜஸ்ட் மிஸ்ட். ஓகேவா? சரி. यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत्। तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च। न्यूनानि चातिरिक्तानि समक्ष्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। नाळैक्कु पाप्पोम. Thank you. Hari Hari Om ji. Thank you. Hari Om ji. Hari Om ji. Hari Om ji. Hari Om.